ॐ नमो भगवते वासुदेवाय। चतुर्थो स्कन्दः अथ द्वादशोऽध्यायः। मैत्रेय उवाच ध्रुवं नृवृत्तं प्रतिबुध्य वैशसा अपेत्य मन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽभ्यवदत्कृताञ्जलिं। धनद उवाच भो भो क्षत्रियदायाद परितुष्टोऽस्मि तेन ख यस्त्वं पिता महादेशाद्वैरं दुःस्यजमद्य जग न भवानवधीक्ष्यन्त्याक्षान् यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्ययभावयोः अहं त्वमित्यपार्थादिः अज्ञानात् पुरुषस्य हि स्वाप्नीवा भात्य तद्ध्यानाम् अद्यया बन्धविपर्ययौ तद्गच्छद्रुवभद्रं ते भगवन्तमधोक्षजम् सर्वभूतात्मभावेन सर्वभूतात्मविग्रहम् भजस्व भजनीयाङ्घ्रीम् अभवाय भवच्छिदम् युक्तं विरहितं शक्त्या गुणमय्यात्ममायया व्रीहीर्वृणीहि कामं नृभयन्मनोगतं मत्तस्त्वमौत्थानपदे विशङ्गितः वरं वरार्कोऽम्बुजनाभपादयो अनन्तरं त्वां वयमङ्गशुश्रुमः। मैत्रेय उवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामतिः हरौ स वव्रे चलितां स्मृतिं यया तरत्ययत्नेन दुरत्ययं तमः तस्य प्रीतेन मनसा त्वां दयित्वा इडविडस्ततः पश्यतोऽन्तर्ददे सोऽपि स्वपुरं प्रत्यपद्यत अधाय च दयज्ञेशं क्रतुभिर्भूरि दक्षिणैः द्रव्यक्रिया देवतानां कर्म कर्मफलप्रदं सर्वात्मन्यच्युतो सर्वे तीव्रौखं भक्तिमौद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितं विभुं तमेवं शीलसम्पन्नं ब्रह्मण्यं दीनवत्सलं गोप्तारं धर्मसेतूनां मेनिरेपितरं प्रजाः षट्त्रिंशद्वर्षासाहस्रं शशासक्षितिमण्डलं भोगै पुण्यक्षयं कुर्वन्न भोगैरशुभक्षयम् एवं बहुसवं कालं महात्मा विचलेन्द्रियः त्रिवर्गौपयितं नीत्वा पुत्रायादान् नृपासनम् मन्यमान इदं विश्वं मायारचितमात्मनि अविद्यारचितस्वप्न गन्धर्वनरगोपरम् आत्मत्रत्यत्यसुहृदो बलमृद्धकोश अन्तःपुरं परिविहार भुवश्चरम्याः भूमण्डलं जलधिमेखलमाकल्लयः कलोपसृष्टमिति सप्रिययौ विशालां तस्यां विशुद्धकरणः शिववार्विहाय बद्ध्वासनं जिदमरुन्मनसा हृताक्षः शूले ददार भगवत्प्रतिरूप एद ध्यायंस्तद्दव्यवहितो वृजसमादौ भक्तिं हरौ भगवति प्रवहन् सहस्र आनन्दबाष्पकलया मुहुरर्ध्यमानः विक्लिद्यमान हृदय पुलगाचिदाङ्गो आत्मा नमस्करदशाविधिमुक्तलिङ्गः सतदर्श विमानाग्र्यं नभत्सोऽवत्तरद्रुवः विभ्राजयद्दश दिशो राकापदिमिवोदितम् तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजे क्षणौ स्थिता ववृष्टभिदधां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञाय तावुत्तमगाय किङ्करा वभ्युत्थितः साध्वसविस्मृतक्रमः ननामनामानि गृणमद्दुद्विषः पार्श्वप्रादान विधिः संहर्ताञ्जलि तं कृष्णपादाभिनिविष्टचेतसं बद्धाञ्जलिं प्रश्रयणं म्रकन्धरं सूननन्दनान्दुवप्रसृत्य सस्मितं प्रत्युच्चतु पुष्करनामसम्मदौ सुनन्दनन्दावूचुच्चतुः भो भो राजन् सुभद्रं ते वाजं नो वहितः शृणु यः पञ्चवत्सत्तपसा भवानन्देवमतितृप्तत् तस्याखिल जगद्धातुरावां देवस्य शार्ङ्गिणः पार्षदाविकसम्प्राप्तौ नेतुं त्वां भगवत्पदं सुदुर्जयं विष्णुपदं चिदं त्वया यत्सूरयो प्राप्य विचक्षते परम् आतिष्ठ तच्चन्द्रदिवारकादयो
ग्रहर्क्षतारा पर्यन्ति दक्षिणम् अनास्तिदं ते पितृभिरैर्यप्यग अप्यगकर्चिचित् आदिष्ट जगदां वन्द्यं तद्विष्णो परमं पदम् एतद्विमान प्रवरमुत्तमम् एतद्विमानप्रवरमुत्तमं श्लोकमौलिना उपस्थापितमायुषन्निरोधुं त्वमर्हसि मैत्रेय उवाच निशम्य वैकुण्ठनियोजमुख्ययोर्मधुच्युतं वाजमुरुक्रमप्रियः कृताभिषेककृतनित्यमङ्गलो मुनीन् प्रणमाशिषमभ्यवादयत् परित्याभ्यर्चुदिष्णाग्र्यं पार्षदावभिदन्त्य च ईयेष तदधिष्ठानं बिभ्रद्रूपं हिरण्मयम् तदोतानपदपुत्रो ददर्शान्दगमागतम् नित्योर्मूर्धनि पदं दत्त्वा आरुरोहाद्भुतं गृहं तदा दुन्दुभयो नेदुर्मृदङ्गपाणवादयः गन्धर्वमुख्या प्रजगु पेदुः कुसुमवृष्टयः सजस्वर्लोकमारोक्ष्यन् सुनीतिं जननीं ध्रुवः अन्वस्मरगदं जित्वा दीनं यास्ये त्रिविष्टभम् इति व्यवसितं तस्य व्यवसाय सुरोतमौ ददर्शयामास दुर्देवीं पुरो यानेन गच्छतिं तत्र तत्र प्रशंस्तभिः पदिवैमानिकैसुरैः अवकीर्यमाणो ददृशे कुसुमै क्रमशो ग्रहान् त्रिलोकीं देवयानेन सोऽधिव्रजमुनीनपि परस्त्याद्यद्ध्रुवगतिर्विष्णो पदमधाभ्यगात् यद्भ्राजमानं स्वरुचैव सर्वतो लोकास्त्रयोह्यनुविभ्राजदन्त एते यन्ना व्रजन्तु जन्तुषु येनानुग्रह व्रजन्ति भद्राणि चरन्ति ये निशं शान्ता समदृशः शुद्धाः सर्वभूतानुरञ्जसाः याद्यञ्च साधुच्यतपदम् अच्युतप्रियबान्धवाः इत्युत्थानपदपुत्रो ध्रुवः कृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामलयः गम्भीरवेगो निमिषं ज्योतिषां चक्रमाहितम् यस्मिन् भ्रमति कौरव्य मेढ्यामिव गवां गुणगा महिमानं विलोक्यास्यौ नारदो भगवान् ऋषिः अतोऽद्यं विदुदन्नो श्लोकान् सत्रे गायत् प्रचेतसां नारदो वाजा नूनं सुनीते पतिदेवताय सप् स्तवप्रभावस्य सुदस्य गातां गतिं दृभृष्टाभ्युपायेन न विद्वेदवेदिनो नैवाधिगन्तुं प्रभवन्ति किं नृपाः यः पञ्चवर्षो गुरुदारवष्करैर्भिन्नेन यादो हृदयेन दूरया वनं मदादेशकरोजितं प्रभुं जिगाय तद्भक्तगुणैः पराजितम् यक्षत्रबन्धुर्भुवि तस्यानिरूढ अन्वारुरुक्षेदभिवर्षभङ्गैः षट्पञ्चवर्षो यदहोभिलभैः प्रसाद्य वैकुण्ठमवापतल्पदं मैत्रेय उवाच एतत्ते विहितं सर्वं यत्पृष्टोऽहमिव त्वया ध्रुवस्योदामाय यश्चरितं सम्मतं सदां दर्श्यं यशस्यमायुष्यं पुण्यं स्वस्त्ययनं महत् स्वर्ग्यं द्रव्यं सौमनस्यं प्रशंस्यमकर्मर्षणं श्रुत्वैतच्छ्रद्धया भीष्मन् अच्युतप्रियचेष्टितं भवेद्भक्तिर्भगवती यया स्यात् क्लेशसंशयः महत्त्वमिच्छतां तीर्थं श्रोतुशीलादयो गुणाः यत्र तेजस्तिजच्छूनां मानो यत्र मनस्विनां प्रयतकीर्तने प्रयातः समवाये द्विजन्मनां सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत् पौर्णमास्यां सिनीवाल्यां द्वादश्यां श्रवणनेथवा दिनक्षये व्यतिपादे सङ्क्रमेऽर्कदिनेऽपि वा श्रावये श्रद्धदानानां तीर्थपादपदाश्रयः नेचं स्तत्रात्मनात्मानं सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञानतत्तत्त्वाय यो दद्यास्तपदे मृदं कृपालोर्दीननाथस्य देवास्तन्स्यानुगृह्णते
इदं मया तेभिहितं कुरुद्वः ध्रुवस्य विख्यातविशुद्धकर्मणः हित्वार्भगक्रीडनकानिमादुर्गृहं च विष्णुं शरणं यो जगाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरितं नाम द्वादशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।